सर्वकामप्रद श्रीगणेशाष्टकम् शर्वेवूचुः यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाभिरासी जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवशङ्घा मनुष्या सदा तं गणेशं नमामो भजामः यतो वह्निभानोद्भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायु यतः स्थावरा जङ्गमा व्रच्छसङ्घाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणा स्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पत् यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः शशेषो बभूव धराधारणेनेकरूपे सशक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात् यः पठे मासमात्रं तु 10 वारं दिने दिने समोचयेत बन्धगतं राजवध्यं न संशयः विद्याकामो लभेत् विद्यां पुत्रार्थीं पुत्रमाप्नुयात् वाञ्छितान् लभते सर्वानेकविंशतिवारतः यो जपेत् परया भक्त्या गजानन परो नरः एवमुक्त्वा ततो देवशान्तर्धानं गतः प्रभुः इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। सर्वकामप्रद श्रीगणेशाष्टकम् शर्वेवूचुः यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाभिरासी जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवशङ्घा मनुष्या सदा तं गणेशं नमामो भजामः यतो वह्निभानो
नमामोद्भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायु यतः स्थावरा जङ्गमा ब्रह्मसङ्घाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणा स्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पत् यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहौ यतः कामएव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे सशक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात् यः पठे मासमात्रं तु 10 वारं दिने दिने समोचयेत बन्धगतं राजवध्यं न संशयः विद्याकामो लभेत् विद्यां पुत्रार्थीं पुत्रमाप्नुयात् वाञ्छितान् लभते सर्वान् एकविंशतिवारतः यो जपेत् परया भक्त्या गजानन परो नरः एवमुक्त्वा ततो देवशान्तर्धानं गतः प्रभुः इति श्रीगणेश पुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। सर्वकामप्रद श्रीगणेशाष्टकं सर्वे ऊचुः यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाभिरासी जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्या सदा तं गणेशं नमामो भजामः यतो वह्निभानोद्भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायु यतः स्थावरा जङ्गमा ब्रह्मसङ्घाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणा स्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पत् यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः
विघ्नास्तथानेकरूपाः यतः शोकमोहौ यतः कामएव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे सशक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात् यः पठे मासमात्रं तु 10 वारं दिने दिने समोचयेत बन्धगतं राजवध्यं न संशयः विद्याकामो लभेत् विद्यां पुत्रार्थीं पुत्रमाप्नुयात् वाञ्छितान् लभते सर्वान् एकविंशतिवारतः यो जपेत् परया भक्त्या गजानन परो नरः एवमुक्त्वा ततो देवशान्तर्धानं गतः प्रभुः इति श्री गणेश पुराणे उपासनाखण्डे श्री गणेशाष्टकं सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। सर्वकामप्रद श्री गणेशाष्टकं सर्वे ऊचुः यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाभिरासी जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंघा मनुष्या सदा तं गणेशं नमामो भजामः यतो वह्निभानोद्भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायु यतः स्थावरा जङ्गमा वृक्षसंघाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरायक्षसंघा यतश्चारणा वारणा स्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पत् यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहौ यतः कामएव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे सशक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं
गजाननन्दभूतम् सदा तं गणेशं नमामो भजामः। श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेत् मासमात्रं तु 10 वारं दिने दिने समोचयेत बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेत् विद्यां पुत्रार्थीं पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वान् एकविंशतिवारतः। यो जपेत् परया भक्त्या गजानन परो नरः एवमुक्त्वा ततो देवशान्तर्धानं गतः प्रभुः। इति श्रीगणेश पुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। सर्वकामप्रद श्रीगणेशाष्टकं सर्वे ऊचुः। यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते। यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासी जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता। तथेन्द्रादयो देवसङ्घा मनुष्या सदा तं गणेशं नमामो भजामः। यतो वह्निभानोद्भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायु। यतः स्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणा स्वापदाश्च। यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषिकाः स्युः। यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पत् यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः। यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे सशक्तः। यतोऽनेकधा स्वर्गलोकाहि नाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेत् मासमात्रं तु 10 वारं दिने दिने समोचयेत बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेत् विद्यां पुत्रार्थीं पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वान् एकविंशतिवारतः। यो जपेत् परया भक्त्या गजानन परो नरः एवं
मुक्त्वा ततो देवशान्तर्धानं गतः प्रभुः। इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। सर्वकामप्रद श्रीगणेशाष्टकं शर्वे ऊचुः। यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेद भिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाभिरासी जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवशङ्घा मनुष्या सदा तं गणेशं नमामो भजामः। यतो वह्निभानोद्भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायु यतः स्थावरा जङ्गमा व्रच्छसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरायक्षसङ्घा यतश्चारणा वारणा स्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पत् यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः शशेषो बभूव धराधारणेनेकरूपे सशक्तः यतोऽनेकधा स्वर्गलोकाहि नाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठे मासमात्रं तु 10 वारं दिने दिने समोचयेत बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेत् विद्यां पुत्रार्थीं पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वान् एकविंशतिवारतः। यो जपेत् परया भक्त्या गजानन परो नरः एवमुक्त्वा ततो देवशान्तर्धानं गतः प्रभुः। इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। सर्वकामप्रद श्रीगणेशाष्टकं शर्वे ऊचुः। यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया
प्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेद भिन्नं सदा तं गणेशं नमामो भजामः यतश्चाभिरासी जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवशङ्घा मनुष्या सदा तं गणेशं नमामो भजामः यतो वह्निभानोद्भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायु यतः स्थावरा जङ्गमा व्रच्छसङ्घाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणा स्वापदाश्च यतः पच्चिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पत् यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपाः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः शशेषो बभूव धराधारणेनेकरूपे सशक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात् यः पठे मासमात्रं तु 10 वारं दिने दिने समोचयेत बन्धगतं राजवध्यं न संशयः विद्याकामो लभेत् विद्यां पुत्रार्थीं पुत्रमाप्नुयात् वाञ्छितान् लभते सर्वानेकविंशतिवारतः यो जपेत् परया भक्त्या गजानन परो नरः एवमुक्त्वा ततो देवशान्तर्धानं गतः प्रभुः इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः।